नमो नमः। अहम डॉक्टर धर्मेंद्र कुमार अग्रवाल, मंत्री संस्कृत भारती ब्रजप्रांत। भवतां सर्वेषां हार्दिक्यं स्वागतम् अभिनन्दनं च व्याहरामि। संस्कृत भारती ब्रजप्रान्तेन आयोजितं संस्कृत सप्ताहस्य अन्तर्गते भवतां सर्वेषां हार्दिक्यं स्वागतम् अस्ति। एषः सप्ताहः 31 जुलाईतः 6 अगस्त पर्यन्तं भविष्यति। सप्ताहे विभिन्नाः बौद्धिककार्यक्रमाः भविष्यन्ति। तेषु पत्राचारः, सरला, संस्कार केन्द्रः, संस्कृत कुटुम्बः, पठन केन्द्रः, भगवद्गीता प्रशिक्षण केन्द्रः अस्ति। 31 दिनाङ्के पत्राचारस्य विषये अस्माकं वित्तकोषात् अवकाशप्राप्त अधिकारी श्रीमान GS पाण्डे महोदय अस्मान् मार्गदर्शनं करिष्यन्ति। अहं तं निवेदयामि, स महोदय अस्मान् मार्गदर्शनं कृत्वा अनुग्रहं कुर्वन्तु इति निवेदनं। धन्यवादः। नमो नमः। सर्वेभ्यः नमो नमः। धन्यवादः श्रीमान डॉक्टर धर्मेन्द्र महोदयः। अद्य अहं संस्कृतभारत्याः एकः बहु प्रचलितः पाठ्यक्रमविषये मम विचाराः प्रस्तुतोऽस्मि। मम परिचयः अस्ति। अहं GS पाण्डे अस्मि। ब्रजप्रान्तस्य पत्राचार पाठ्यक्रमस्य प्रमुखोऽहम् अस्मि। पूर्वे अहं संस्कृतभाषाविषये किञ्चित् वदामि। विश्वस्य उपलब्धासु भाषासु संस्कृतभाषा प्राचीनतमा भाषा अस्ति। भाषेयम् अनेकासां भाषाणां जननी मता, यस्य अस्य प्रतिष्ठा देववाणीरूपेण अपि वर्तते। प्राचीनयोः ज्ञानविज्ञानयोः निधिः अस्यां सुरक्षिताः। अस्माकं सम्पूर्णं कर्मकाण्डपद्धतिः संस्कृते अस्ति। अस्माकं सम्पूर्णं कर्मकाण्डं संस्कृतं विना न भवति। आचार्याः सर्वदा संस्कृतेन मन्त्राणि वदन्ति एवं अनुष्ठानं पूर्णं कुर्वन्ति। संस्कृतस्य महत्त्वविषये केनापि बहु समीचीनरूपेण कथितं। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतस्तथा। इयं भाषा अतीव वैज्ञानिकी। केचन कथयन्ति यत् संस्कृतमेव संगणकस्य कृते सर्वोत्तमा भाषा। अस्य वाङ्मयं विषये वयं सर्वे जानीमः। अस्याः वाङ्मयं वेदैः, पुराणैः, नीतिशास्त्रैः, चिकित्साशास्त्रादिभिश्च समृद्धम् अस्ति। कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमम्। कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धम् अस्ति। गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमम् आर्यभट्टः अकरोत्। चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम्। संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते तेषु वास्तुशास्त्रं, रसायनशास्त्रं, खगोलविज्ञानं, ज्योतिषशास्त्रं, विमानशास्त्रम् इत्यादीनि उल्लेखनीयानि। अतः केचन कथयन्ति यत् संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते। एषा धारणा समीचीना नास्ति। संस्कृतग्रन्थेषु मानवजीवनाय विविधाः विषयाः समाविष्टाः सन्ति। महापुरुषाणां मतिः, उत्तमजनानां श्रुतिः, सामान्यजनानां जीवनपद्धतिः च वर्णिताः सन्ति। अतः अस्माभिः संस्कृत अवश्यमेव पठनीयम्। अत्र एकं प्रश्नं बहुधा प्रौढानां वरिष्ठानां मनसि
निश्चितरूपेण उदेति। प्रश्नमस्ति यदि बाल्यकाले वयं संस्कृताध्ययनं न कृतवन्तः तर्हि वरिष्ठानां कृते अन्येषां कृते सर्वेषां कृते च संस्कृताध्ययनस्य व्यवस्था इदानीम् अस्ति वा? प्रश्नस्य उत्तरम् अस्ति, निश्चितरूपेण व्यवस्था अस्ति। संस्कृताध्ययनस्य व्यवस्था सर्वदा सर्वेषां कृते अस्ति। संस्कृताध्ययने वयः किञ्चित् बाधा नास्ति। अग्रे अहं वदामि कथं भवान् सरलतया संस्कृतस्य अध्ययनं कर्तुं शक्यते। प्रथमम् अत्र अहं भर्तृहरिः नीतिशतकस्य श्लोकसङ्ख्या 19 वाचनं करोमि। कृपया पश्यतु श्लोकमाध्यमेन कविः परम सुसंस्कृत संस्कृतभाषा विषये किं कथयति। श्लोकमस्ति, केयूराणि न विभूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वाण्येकासमलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम्। इदानीं प्रथमम् अहं किञ्चित् संस्कृतभारती विषये अत्र वदामि। संस्कृतभारती संस्था संस्कृतस्य प्रचारार्थे प्रसारार्थे बहु कार्यं करोति। संस्कृतभारती संस्था 19 शताब्द्याः 81तमे वर्षे आरब्धाः। संस्कृतभारती संस्कृतस्य संरक्षणार्थे संवर्धनार्थं प्रसारणार्थं च अविच्छिन्नरूपेण निरन्तरं कार्यं कुर्वती अस्ति। संस्कृतस्य सर्वतोमुखविकासं सम्पाद्य भारतस्य सर्वाङ्गीणोन्नति सम्पादनमेव संस्कृतभारत्याः चरमं लक्ष्यम्। संस्कृतभारत्याः विभिन्नानि घटकाः सम्पूर्णे भारते कार्यरताः सन्ति। प्रत्येकघटकस्य कृते तु लक्ष्यं भवति संस्कृतस्य विकासाय कार्यकरणं राष्ट्रोन्नतिसम्बन्धिषु कार्येषु सहभागाः चेति। अत्र संस्कृतमाध्यमेन संस्कृतस्य शिक्षणं भवेत्। एतस्याः संस्थायाः प्रधानकार्यालयः देहल्यां विद्यते। संस्कृतभारत्याः एकः प्रमुखः प्रकल्पः अस्ति दूरस्थशिक्षणं। दूरस्थशिक्षणं कृते संस्कृतभारत्याः पत्राचारमाध्यमेन संस्कृतस्य पाठनस्य व्यवस्था विश्वे अस्ति। अद्य अस्माकं संस्कृतसप्ताहस्य प्रथमदिवसे एतत् विषये पत्राचारपाठ्यक्रमविषये अहं विस्तरेण वदामि। पत्राचारमाध्यमेन बहूनां संस्कृतविषयाणां बहुविधपाठ्यक्रमाः भवितुम् अर्हन्ति। इदानीम् अहं संस्कृतभारत्या पत्राचारपाठ्यक्रमविषये विस्तरेण वदामि। पत्राचारद्वारा संस्कृतपाठ्यक्रमान्तर्गते भवान् स्वगृहे उपविश्य सौलभ्यानुगुणं संस्कृतस्य अध्ययनं कर्तुं शक्यते। पत्राचारपाठ्यक्रमस्य 4 स्तराः सन्ति। प्रतिस्तरं 6
षट् मासात्मकः अवधि ते चत्वारः स्तराः क्रमानुसारेण सन्ति प्रवेशः परिचयः शिक्षा तथा कोविदः। चतुर्णां स्तराणाम् अनन्तरं भवान् संस्कृत वाङ्मयं काव्यानि भगवद्गीताम् अन्यदर्शन ग्रन्थान् च पठितुम् अपेक्षितं ज्ञानं प्राप्स्यति। अपि च भवान् सरल संस्कृतेन वक्तुं लेखान् लेखितुं च प्रभविष्यति। यद्यपि अनिवार्यता नास्ति यत् अत्र प्रवेशात् पूर्वं संस्कृतभारत्याः 10 दिवसीय संस्कृत संभाषण शिबिरे प्रतिभागिता कृतवान् तत् बहु लाभदायकं भवति। एषः पाठ्यक्रमः 16 वर्षायुसीमातः उपरि वयोपरिमितानां कृते रचितः। अत्र पूर्वयोग्यता कापि अपेक्षिता नास्ति। पञ्जीकरणानन्तरं पाठ्यपुस्तकानि पत्राचारमाध्यमेन भवतः गृहे आगच्छन्ति। प्रति पाठ्यक्रमम् अन्ते मूल्याङ्कनाय संस्कृतभारत्या काचित् परीक्षा सञ्चाल्यते। तत्र उत्तीर्णेभ्यः प्रमाणपत्रं प्रदीयते। स्पष्टोच्चारण ज्ञानार्थं संस्कृतभारत्या प्रवेशपरिचया पाठ्यक्रमयों निमित्तं श्रव्यसान्द्रमुद्रिका अपि प्रकाशिता अस्ति। पत्राचार पाठ्यक्रमस्य 11 भाषामाध्यमेषु चालितम् अस्ति। पत्राचार पाठ्यक्रमः 11 भाषामाध्यमेषु चालितम् अस्ति। 11 भाषासु कन्नड़, आंग्ल, हिंदी, मराठी, गुजराती, तमिल, मलयालम, तेलुगु, असमिया, बंगला, उड़िया च सन्ति। अहं पूर्वैः सूचितवान् प्रतिस्तरस्य अवधिः 6 मासाः अस्ति। प्रतिस्तरस्य शुल्कं 300 रूप्यकाणि अस्ति। वर्षे द्विवारं फरवरी मासे अगस्त मासे च परीक्षा भवति। उदाहरणस्वरूपेण प्रवेशस्तरे भवान् किं पठति तस्य विषये अपि अहं विवरणं दास्यामि। स्तरान्तर्गते संस्कृतभाषायां देवनागरीलिप्यां च प्रवेशः शब्दसम्मतेः अनिर्वचनीय अभिवर्धनं दैनन्दिनव्यवहारे विचाराणां संस्कृतेन व्यक्तीकरणं सरल संस्कृत संभाषणार्थम् अपेक्षितस्य सामान्यव्याकरणस्य अवगमनं संस्कृत श्लोकेषु प्रयुक्तानाम् अधिकाधिकपदानाम् अवगमनं द्वितीयं परिचयः स्तरे कालः प्रयोगश्च अत्सन्धे परिचयः संस्कृतवाङ्मयस्य परिचयः तथा पदान्वयः आदि अस्ति। पत्राचार पाठ्यक्रमस्य इदानीं पञ्जीयनम् ऑनलाइन माध्यमेन भवति। भवान् स्मार्टफोन अथवा संगणक द्वारा पञ्जीकरणं सरलतया कर्तुं शक्यते। फोन अथवा संगणके इंटरनेटस्य व्यवस्था अपेक्षिता अस्ति। शुल्कस्य प्रेषणमपि भवान् ऑनलाइन माध्यमेन नेट बैंकिंग अथवा ATM माध्यमेन सरलतया कर्तुं शक्यते। एतत् कृते भवान् संस्कृतभारत्याः जालपुटे गत्वा बहु सरलतया पञ्जीकरणं कर्तुं शक्यते। भवतः ईमेल अपि आवश्यकम् अस्ति। ईमेल माध्यमेन भवान् सम्पूर्णसूचना अथवा अपेक्षितं विवरणं प्राप्तुं कर्तुं शक्यते। इदानीम् अहं व्रजप्रान्तस्य पत्राचार पाठ्यक्रमस्य विवरणम् अपि प्रस्तुतोऽस्मि। व्रजप्रान्तस्य पत्राचार पाठ्यक्रमस्य एकः कार्यालयः अत्र सरस्वतीकुण्ड मध्ये देहली मथुरा रोड निकटे चलति। अस्माकं कार्यालये एकः
कक्षस्य व्यवस्था अस्ति, तत्र संस्कृतस्य पाठनं तथा परीक्षा आदि भवति। अस्माकं केन्द्रे, अस्माकं प्रान्ते बहु छात्राः पञ्जीकृताः सन्ति। इदानीं 65,200 छात्राः पञ्जीकृताः सन्ति। ऑनलाइन माध्यमेन 42 छात्राः पञ्जीकृताः सन्ति। आहत्य 300 छात्राः पत्राचार पाठ्यक्रमे पञ्जीकृताः सन्ति। अत्र मम एकः सुझावः अस्ति। भवान् पत्राचार पाठ्यक्रमे पञ्जीकरणानन्तरं स्वपरिजनानां, मित्राणां, सहपाठिनां च मिलित्वा एकः समूहस्य निर्माणं कर्तुं शक्यते। समूहे विचाराणाम् आदानप्रदानं सरलतया कर्तुं शक्यते। समूहस्य निर्माणं वाट्सएप् मध्ये अपि कर्तुं शक्यते। तत्र भवान् मिलित्वा संस्कृतस्य अध्ययनं, सम्भाषणं च सरलतया कर्तुं शक्यते। एषः प्रयोगः बहु सफलीभूतं भविष्यति। एषः मम अनुभवम् अस्ति। भवन्तः शीघ्रं पत्राचार माध्यमेन संस्कृताध्ययनाय पञ्जीकरणं कुर्वन्ति, एतत् मया अपेक्षितम्। भवान् कोरोना कालं सर्वत्र विद्यते, इदं सर्वे जानन्ति। लॉकडाउन अपि सर्वत्र भवति। जनाः गृहे उपविशन्ति, कोऽपि कार्यं न कुर्वन्ति। समयस्य उपलब्धता तत्र अस्ति। अतः मम विचारः अस्ति, अस्य समयस्य बहु सफलतारूपेण उपयोगं वयं संस्कृताध्ययनं कर्तुं शक्यते। अतः भवान् लॉकडाउन मध्ये निश्चितरूपेण संस्कृतस्य अध्ययनं करोतु। संस्कृतभारत्याः ऑनलाइन सम्भाषणशिबिराः अपि चलन्ति। वर्तमाने JNU तथा संस्कृतभारत्याः एकः शिबिरं चलति। तत्र भवान् संस्कृतस्य सम्भाषणं बहु सरलतया कर्तुं शक्यते। अतः मम निवेदनम् अस्ति, भवान् निश्चितरूपेण संस्कृतभारत्याः सेवाः प्राप्तुं करोतु तथा संस्कृतस्य अध्ययनं निश्चितरूपेण करोतु। इदं मम विश्वासः अपि अस्ति। जयतु संस्कृतं, जयतु भारतं। जयतु संस्कृतं, जयतु भारतं। धन्यवादाः। नमो नमः।